सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। मैत्र्याः सीमा। देवदत्तः नाम राजा पूर्वम् आसीत्। तस्य भवनस्य वाटिकायां काचित् चटका निवसति स्म। राजा देवदत्तः पक्षिणां भाषां जानाति, अतः सः चटकया सह सम्भाषणं करोति। एकस्मिन् दिने राजकुमारेण सह राजा वाटिकां गत्वा चटकया सह सम्भाषणं कृतवान्। तदा चटका मया पुत्रः प्राप्तः अस्ति इति उक्त्वा स्वशावकं राज्ञे अदर्शयत्। राजा तं शावकं दृष्ट्वा नितरां सन्तुष्टः अभवत्। चटकायाः राजकुमारस्य च मैत्री प्रवृद्धा। चटका राजकुमारं प्रीत्या एव पश्यति स्म। सा आहारार्थं गत्वा प्रत्यागमनसमये फलद्वयम् आनीय एकं राजकुमाराय अन्यत् स्वशावकाय च ददाति स्म। एकस्मिन् दिने प्रातः चटका आहारार्थं गता आसीत्। तदा राजकुमारः चटकायाः नीडस्य समीपम् आगतवान्। राजकुमारस्य मनसि दुर्विचारः आविष्टः। सः चटकशावकं स्वीकृत्य मारितवान्। किञ्चित् समयानन्तरं माता चटका तत्र आगता। स्वस्य शावकस्य मरणस्थितिं दृष्ट्वा दुःखिता सा अश्रूणि अश्रावयत्। मम पुत्रस्य मरणस्य कारणं राजकुमारः एव इति चिन्तयित्वा सा नीडात् राजभवनं गत्वा चञ्च्वा राजकुमारस्य नेत्रयोः नाशं कृतवती। राजा एतं विषयं ज्ञातवान्। स्वस्य पुत्रस्य एव दोषः इति अवगतवान् सः चटकया कृतम् अपराधं क्षान्तवान्। ततः चटका राजानं नमस्कृत्य अवदत्, महाराजा, इतः परम् अहम् अत्र वासं कर्तुं न इच्छामि, अतः देशान्तरं गमिष्यामि। तदा राजा उक्तवान्, किमर्थम् एवम् उच्यते? किं मया प्रमादः आचरितः? मम पुत्रस्य एव दृष्टहानिः जाता चेदपि अहं तव विषये न्याय्यम् एव व्यवहारं कृतवान्। एवं स्थिते अपि अन्यत्र गमनं किमर्थं चिन्त्येत? अत्रैव वासं कुरु कृपया इति। किन्तु चटकया एषः प्रस्तावः न अङ्गीकृतः। सा अवदत्, महाराज, भवत्पुत्रेण मम पुत्रः मारितः। मया च भवत्पुत्रस्य दृष्टिहानिः कल्पिता इति तु सत्यम्। एवं परस्परविरोधः यत्र स्यात् तत्र वासः न करणीयः। इदानीं भवान् मां क्षान्तवान् स्यात् चेदपि अग्रे पुत्रः यदा यदा दृश्येत तदा तदा मया कृतः दोषः भवता स्मर्येत एव। तदवसरे न्यायदृष्टिः विलुप्ता भवेत्। अतः अधुनैव अहम् इतः प्रस्थानं करोमि इति उक्त्वा आकाशे उड्डीय अगच्छत्।